यस्य वाचिकं सर्ववाङ्मयं आदिकं भुवनं यस्य वाचिकं सर्ववाङ्मयम् आहार्यं चन्द्रतारादि वन्दे सात्विकं शिवम् आहार्यं चन्द्रतारादि वन्दे सात्विकं शिवम् आदिकं भुवनं यस्य वाचिकं सर्ववाङ्मयम् आदिकं भुवनं यस्य वाचिकं सर्ववाङ्मयम् आहार्यं चन्द्रतारादितं वन्दे सात्विकं शिवम् आहार्यं चन्द्रतारादितं वन्दे सात्विकं शिवम् सात्विकं शिवम् शिवम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो गुरु साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो गुरु साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः तस्मै श्री